अथ श्री पंचमुख हनुमत् कवचम्। ॐ श्री पंचवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमत् कवचस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पंचमुख विराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्ति, क्रौं कीलकं, क्रुं कवचं, क्रैं अस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि, शृणु सर्वाङ्गसुन्दरी, यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं, पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं, बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं, कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं, दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्, अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्, अत्युग्रतेजोवपुषं भीषणं भयनाशनं, पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं, सर्वनागप्रशमनं विषभूताधिकृन्तनम्, उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं, पातालसिंहवेताल ज्वररोगादिकृन्तनम्, ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं, येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं, जघान शरणं तस्यास्वर सर्वशत्रुहरं परं, ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं, खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं, मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं, भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्, एतान्यायुधजालानि धारयन्तं भजाम्यहं, प्रेतासनोपविष्टं तं सर्वाभरणभूषितं, दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं, सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं, पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं, शशाङ्कशिखरं कपिराजवयं, पीताम्बरादिमुकुटैरुपशोभिताङ्ग, पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि, मर्कटेशं महोत्साहं सर्वशत्रुहरं परं, शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले, यदि नश्यति नश्यति शत्रुकुलं, यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पंचमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकं श्रीरामदूत हनुमत्प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानरनारसिंह खगराट् क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मंत्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्र निर्लंघनाय पिंगलनयनायामित विक्रमाय सूर्यबिंबफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालंकृताय संजीवनी संजीवितांगदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकंध विश्वंधनाय रामेष्ठाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ॐ टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुख हनुमते टम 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 सकल शत्रु संहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पंचमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पंचमुखवीर हनुमते स्वाहा। भूत प्रेत पिशाच ब्रह्मराक्षस साकिनी डाकिन्यन्तरिक्षग्रह परयंत्र परमंत्रोच्चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचंद्रवर प्रसादाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर। एकवारं जपेस्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं। चतुर्वारं पठे नित्यं सर्वरोगनिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षट्वारं च पठे नित्यं सर्वदेववशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं इष्टकामार्थसिद्धिदं। नववारं पठे नित्यं राजभोगमवाप्नुयात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं संपूर्णम्। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं। बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं। दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजोवपुषं भीषणं भयनाशनं। पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं। सर्वनागप्रशमनं विषभूताधिकृन्तनम्। उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं। पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं। येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं। जघान शरणं तस्यास्वर सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं। मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहं। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं। पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं। शशाङ्कशिखरं कपिराजवयं। पीताम्बरादिमुकुटैरुपशोभिताङ्ग। पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं। शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं। यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अंजनीसुत इति कीलकं श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मंत्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्र निर्लंघनाय पिंगलनयनायामित विक्रमाय सूर्यबिंबफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालंकृताय संजीवनी संजीवितांगदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकंध विश्वंधनाय रामेष्ठाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ॐ टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुख हनुमते टम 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 सकल शत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुखहनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीर हनुमते स्वाहा। भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिन्यन्तरिक्षग्रह पर्यन्त्र परमन्त्रोच्चाटनाय स्वाहा। सकलप्रयोजन निर्वाहकाय पञ्चमुखवीर हनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपेस्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवं कवचस्मरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं सम्पूर्णम्। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूताधिकृन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यास्वर सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखम्। पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं। शशाङ्कशिखरं कपिराजवयं पीताम्बरादिमुकुटैरुपशोभिताङ्ग। पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं। शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अंजनीसुत इति कीलकं। श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट् क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा। हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मन्त्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्र निर्लंघनाय पिंगलनयनायामित विक्रमाय सूर्यबिंबफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालंकृताय संजीवनी संजीवितांगदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकंध विस्वंधनाय रामेष्ठाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ॐ टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं। यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते टं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीर हनुमते स्वाहा। भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिन्यन्तरिक्षग्रह पर्यन्त्र परमन्त्रोच्चाटनाय स्वाहा। सकलप्रयोजन निर्वाहकाय पञ्चमुखवीर हनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपेस्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवं कवचस्मरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं सम्पूर्णम्। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूताधिकृन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं। दानवान्तकरं परं। येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यास्वर सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं। पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं शशाङ्कशिखरं कपिराजवयं पीताम्बरादिमुकुटैरुपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अंजनीसुत इति कीलकं श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मंत्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्र निर्लंघनाय पिंगलनयनायामित विक्रमाय सूर्यबिंबफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालंकृताय संजीवनी संजीवितांगदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकंध विस्वंधनाय रामेष्ठाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुं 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धं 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 शत्रुस्तंभनाय स्वाहा। ॐ टं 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 कूर्ममूर्तये पंचमुखवीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुख हनुमते टं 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 सकल शत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पंचमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पंचमुखवीर हनुमते स्वाहा। भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिन्यन्तरिक्षग्रह पर्यंत्र परमंत्रोच्चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुखवीर हनुमते श्रीरामचंद्रवर प्रसादाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपेस्तोत्रं सर्वशत्रु निवारणं द्विवारं तु पठे नित्यं पुत्रपौत्र प्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवं कवचस्मतरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं संपूर्णम्। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं। पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूताधिकृन्तनम्। उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यास्वर सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं। पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं शशाङ्कशिखरं कपिराजवयं पीताम्बरादिमुकुटैरुपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अंजनीसुत इति कीलकं श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट् क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मंत्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्त समुद्र निर्लंघनाय पिंगल नयनायामित विक्रमाय सूर्यबिंब फल सेवनाय दुष्ट निवारणाय दृष्टि निरालंकृताय संजीवनी संजीवितांगदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकंध विश्वंधनाय रामेष्ठाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ओम हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ओम हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ओम हरिमर्कट मर्कटाय खेम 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 मारणाय स्वाहा। ओम हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ओम हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ओम टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ओम कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ओम पूर्वकपिमुखाय पंचमुख हनुमते टम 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 सकल शत्रु संहारणाय स्वाहा। ओम दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ओम ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकल भूत प्रेत मदनाय स्वाहा। ओम पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मम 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 सकल विषहराय स्वाहा। ओम उत्तरमुखायादिवराहाय लम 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 नृसिंहाय नीलकंठमूर्तये पंचमुख हनुमते स्वाहा। ओम ऊर्ध्वमुखाय हयग्रीवाय रुम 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 रुद्रमूर्तये सकल प्रयोजन निर्वाहकाय स्वाहा। ओम अंजनी सुताय वायुपुत्राय महाबलाय सीता शोक निवारणाय श्रीरामचंद्र कृपा पादुकाय महावीर्य प्रमथनाय ब्रह्मांडनाथाय कामदाय पंचमुख वीर हनुमते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस साकिनी डाकिन्यंतरिक्ष ग्रह परयंत्र परमंत्रोच्चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचंद्र वर प्रसादाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपेस्तोत्रं सर्वशत्रु निवारणं द्विवारं तु पठे नित्यं पुत्र पौत्र प्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मतरणेनेव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं संपूर्णम्।